पञ्चश्लोकी गणेशपुराणम् श्रीविघ्नेशपुराणसारमुदितं व्यासाय धात्रा पुरा तत्खण्डं प्रथमं महागणपतेश्चोपासनाख्यं यथा संहर्तुं त्रिपुरं शिवेण गणपः पूजनं कृतं पूजनम् कर्तुं सृष्टिमिमांस्तुतः स व्यासेन बुद्ध्याप्तये सङ्कष्ठ्याश्च विनायकस्य च मनोस्थानस्य तीर्थस्य वै दूर्वाणां महिमेति भक्तिचरितं तत्पार्थिवस्यार्चनम् तेभ्यो यैर्यधभीप्सितं गणपतिस्तत्प्रतुष्टो ददौ ताः सर्वानसमर्थ एवं कथितुं ब्रह्मा कुतो मानवः क्रीडाकाण्डमथो वदे कृतयुगेष्वे तच्छवी काश्यपः सिंहाङ्कः सविनायको दशभुजो भूत्वाथ काशिम् ययो हत्वा तत्ररान्तकम् तदनुजम् दानवम् त्रेतायाम् शिवानन्दनो रसभुजो जातो मयूरध्वजः हत्वा तं कमलासुरञ्च सगणं सिन्धुं महादैत्यपम् सुते कमलजस्तस्मै च ज्ञानं ददौ द्वापारे तु गजाननो युगभुजो गौरीसुतः सिन्धुरम् सम्मर्ध्यस्वकरेण तं निजमुखे चाखुध्वजो लिप्तवान् गीताया उपदेशये हि कृतो राज्ञेवरेण्याय वै तुष्टायाथ च दूम्रकेतुरभिदो विप्रः सधर्मर्धिकः अश्वाङ्को द्विभुजोऽ सितो गणपतिम्लेच्छान्तकः क्रीडाकाण्डमिदं गणस्य हरिणा प्रोक्तं विधात्रे पुरा एतत् श्लोकसुपङ्कजं प्रतिदिनं भक्त्या पठेद्यः पुमान् निर्वाणं परमं स सकलान् भुक्त्वा सुभोगानपि इति पञ्चश्लोकी गणेशपुराणम्